भगवते रुद्राया ओम् नमस्ते रुद्रमण्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या न इषु शिवतमा शिवम् बभूव ते धनुः शिवा शरव्या या नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरापापकाशिनी पापकाशिनी नस्तनुवाशन्तमया गिरिशन्ताभि चाकशीः यामिषुम् गिरिशन्त बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि पुरुषम् जगत् शिवे नव च सात्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगदयक्ष्मगुम्सुमनासत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहेश्च सर्वा आञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सु मङ्गलः ये रुद्रा अभितो दिक्ष श्रिता सहस्रशो महे असव्यो असव्योपसर्पति नीलग्रेवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि स दृष्टो मृडयाति नः नमो अस्तु नीलग्रेवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वा नोऽहम् तेभ्यो करन् नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञियोज्या याश्च ते हस्त इषभः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षशते शुधे। निषे मुखा शिवो नः सुमना भव विद्यम् धनु गोविन्द साई कृष्ण गोविन्द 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 साई कृष्ण साई कृष्ण गोविंद गोविन्द साई कृष्ण गोविन्द गोविन्द गोपाल साई कृष्ण गोविंद गोविंद गोपाल कृष्ण गोविंद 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 साई कृष्ण गोविंद गोविंद साई कृष्ण गोविंद गोविंद साई कृष्ण गोविंद गोविंद साई कृष्ण गोविंद విదాయునై మార్స్తారలైన వాంచనన మరి కామరణి పరమశక్తికి వేలకొద్ది వీలంత పాలు పోస్తే కొన్ని వేల వేల వీలంత పాలు మాంటని నొందితారు అది తప్పదు అది సత్యం నక్షత్ర హారత నిర్నస్పద కృత్తిక నక్షత్రం దేవమింద్రి నక్షత్ర హారతందర్శయమే ఓ जय जगदीश हरि स्वामी सती साई हरे भक्त जना सं रक्षक भक्त जना संरक्षक हरे राम कृष्ण वासुदेव नारायण हरि हरि हरिहरि कृष्ण वासुदेव नारायण हरि हरि राम कृष्ण वासुदेव नारायण हरि हरि वासुदेव नारायण हरि हरि विश्वरूप वासुदेव नारायण हरि हरि नारायण हरि हरि ओं नारायण हरि हरि